ज्वालमालाकुलं भाति विश्वस्यायतनं महत् सन्ततकोशिलाभिस्तुलम्बत्याकोशसन्निभम् तस्यान्ते सुशिरकं सूक्ष्मं तस्मात् सर्वं प्रतिष्ठितम् तस्य मध्ये महानग्निर्विश्वार्चर्विश्वतो मुखः सोऽग्रभुग्विभजन्तिष्ठन्नाहारमजरः कविः तिर्यगोर्ध्वमधः शायीरश्मयस्तस्य सन्तता सन्तापयति स्वं देहमापादतलमस्तकः तस्य मध्ये वह्निशिखा अणीयोर्ध्वा व्यवस्थितः नीलतो यदमध्यस्ताद्विद्युल्लेखेव भास्वरा नीवारशोकवत्तन्वी पीताभास्वत्यनोपमा तस्याः शिखाया मध्ये परमात्मा व्यवस्थितः स ब्रह्म स शिवः स हरिः सेन्द्रः सोऽक्षरः परमस्वराट् ऋतकं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्।